नमो नमः मम मित्रेभ्यः। अहं सर्वेषां प्रिया शोमा। अहं ह्यः एकं स्थानं गतवती। तस्य चित्रम् अत्र अस्ति। अहं बहु पानीपूरीं खादितवती। सज्जीकृत्वा अहं गच्छामि। मम मनसि बहु आनन्दः आगच्छति। अहं चित्रं नीतवती। बहूनि चित्राणि अत्र सन्ति। अहं मम मित्राणां कृते दर्शयामि। सर्वे वदन्तु कथं दृश्यते। यदि सम्यक् दृश्यते तर्हि वदन्तु, यदि न सम्यक् दृश्यते तर्हि तदापि वक्तुं सर्वे शक्नुवन्ति, परन्तु संस्कृतेन। नमो नमः।